सेरिव वणिक जातकम्। पुरा बोधिसत्त्वः वैश्यकुले अजायत। वयः प्राप्ते सः अन्धपुर नामके नगरे परिभ्रमन् व्यापारं कर्तुम् अगमत्। तस्मिन् नगरे एकः निर्धनश्रेष्ठकुलः वसति स्म। तस्य सर्वे पुत्रभ्रातृकाः विनष्टाः आसन्। आर्यकया सार्धम् एका बालिका एव अवशिष्टा अभवत्। द्वे अपि परेषां भृतिं कृत्वा जीवनयापनम् अकुरुताम्। तद्गृहे एका पुरातनी सुवर्णस्थाली आसीत्, या अनुपयोगात् अतिमलिना, दर्शने च अशोभना प्रतिभाति स्म। ते तस्याः सुवर्णत्वं न अजानीताम्। एकस्मिन् दिने सेरिव नामा कश्चन लुब्धो वणिक् तस्मिन् नगरे आभूषणं विक्रीणानः गृहद्वारं प्राप्तः। सा कुमारिका तं दृष्ट्वा आरिकाम् अवदत्, अम्बु, मह्यम् एकं प्रसाधनं क्रीणे। आरिका अवदत्, पुत्री, दुर्गताः वयं किं दत्त्वा क्रीणीमः। बालिका अवदत्, इयं स्थाली अस्ति किल, इमां दत्त्वा ग्रहाण। माता अवदत्, अस्तु, पृष्ट्वा जानीहि ददाति किञ्चित् वा। बालिका तम् आहूय अवदत्, आर्य गृहीत्वे मां स्वभगिन्यै किञ्चित् देहि। वणिक् स्थालीं हस्तेन गृहीत्वा लेखया तस्याः सुवर्णभावं ज्ञात्वा मनसि अचिन्तयत्, कथं न आभ्यां किञ्चित् अदत्त्वैव इमां पात्रिकां हरिष्याणि। सो वदत्, अस्यास्तु अर्धमासकमपि मूल्यं न भवति। इत्युक्त्वा सक्रोधं स्थालीं भूम्यां प्रक्षिपन् उत्थाय प्राक्रमत्। ततो बोधिसत्त्वः आभूषणानि विक्रीणानः तदेव गृहद्वारं प्राप्त्वा आह, मुक्तां गृह्णीत, मुक्तां गृह्णीत। पुनः सा कुमारिका तथैव आरिकां प्रसाधनं क्रेतुं प्रार्थयत्। आरिका अवदत्, पुत्री, प्रथमा वणिक् तु स्थालीं भूम्यां क्षिपन् गतः, इदानीं किं दत्त्वा प्रसाधनं ग्रहीष्यामः। बालिका अवदत्, अम्ब, स वणिक् परुषवाचकः आसीत्, अयं पुनः सरलहृदयः, आशासे अयं गृहणीयात्। आरिका अवदत्, अस्तु, आकारय। सा तम् आहूय स्थालीम् अदात्। बोधिसत्त्वः स्थालीं गृह्णन् एव तस्याः स्वर्णभावं ज्ञात्वा अवदत्, अम्ब, यन्तु शतसहस्र मूल्यका अस्ति, एतन्मूल्यकं प्रसाधनं तु अस्मत् पार्श्वेऽपि नास्ति। आरिका अवदत्, आश्चर्यं, प्रथमा वणिक् इमाम् अर्धमाशकमपि न मत्वा भूमौ क्षिप्त्वा गतः, अथ त्वं वदसि यत् शतसहस्र मूल्यकम् अस्ति, इयं पुनः तव पुण्येन एव सुवर्णताम् आप्नोत्, अत इमां त्वमेव गृहाण, एतत् कृते मम पुत्रय केवलं हारमेकं देहि। बोधिसत्त्वस्य पार्श्वे तदानीं हस्तगतानि पञ्चशत कार्षापणानि, पञ्चशत मूल्यकानि वस्तूनि च आसन्। स सर्वं दत्त्वा प्राक्रमत्। किञ्चित् कालानन्तरं सः लुब्धः वैश्यः पुनः तद्गृहं गत्वा बालिकाम् आह, आनय तत् स्थालिकां, युष्मभ्यं किञ्चित् दास्यामि। तत् श्रुत्वा बालिका तं भर्त्सयन्ती आह, त्वम् अस्माकं शतसहस्र मूल्यकं पात्रम् अर्धमासिकेणापि अतुल्यम् इति उक्तवान्, परम् एकः धार्मिक वणिक् अस्मभ्यं सहस्रं दत्त्वा तत् आदाय गतः। इति श्रुत्वा वणिक् शोक विस्मयान्वितः अभूत्। सः सर्वस्वं तत्रैव क्षिप्त्वा बोधिसत्त्वस्य अनुपदम् अधावत्, मया शतसहस्र मूल्या स्थाली विसृष्टा। इति मुहुर्विचिन्त्य प्रमत्तो धावन् धावन् पतितः मृतश्च।